जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 9 श्लोका नंबर 46। मुक्ताहारवृताश्चान्याः काश्चित् प्रस्रस्तवाससः व्याविद्धरशनादामाः किशोर्यैव वाहिताः अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदितः फुल्ला लता इव महावने चन्द्रांशुकिरणाभाश्च हाराः कासाञ्चिदुद्गताः हंसा इव बभुः सुप्तास्तनमध्येषु योषिताम् अपरासां च वैदूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवोपेताश्चक्रवाकोपशोभिताः आपगा इव तारेजुर्जघनैः पुलिनैरिव किङ्किणीजालसङ्काशास्ता हेमविपुलाम्बुजाः भावग्राहा यशस्तीरास् सुप्ता नद्य इव बभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषां मुखमारुतसङ्कम्पैर्मन्दं मन्दं च योषिताम् शर्करासवगन्धः स प्रकृत्या सुरभिः सुखः तासां वदननिःश्वाससिषेवे रावणं तदा रावणाननशङ्काश्च काश्चिद्रावणयोषितः मुखानि च सपत्नीनामुपाजिघ्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरात् पङ्कमन्यस्यास्तस्याश्चाप्यपरा कुचौ ऊरुपार्श्वकटिपृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वाः सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण त्रिमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमाला ग्रथितं संसक्तकुसुमोच्चयम् प्रतिवेष्टितसुस्कन्धमन्योन्यभ्रमराकुलम्
आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकशक्य आधातुं भूषणाङ्गाम्बरस्रजाम् रावणे सुखसंविष्टे ता स्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव राजर्षिविप्रदैत्यानां गन्धर्वाणां च योषितः रक्षसां चाभवन् कन्यास्तस्य कामवशङ्गताः युद्धकामेन ताः सर्वा रावणेन हृता स्त्रियः समदामदनेनैव मोहिताः काश्चिदागताः न तत्र काश्चित् प्रमदः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजां तु न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा महाराक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च सोचिन्तयदात्तरूपः ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 9मः सर्गः जानकीकान्तस्मरणं जय जय राम राम।